अस्मत् श्री गुरुचरारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणि कृतविदुः फलीकृतवासुकिः भवो भवतु भव्याय देहताण्डवपण्डितः। अद्य चिन्तनविषयः जलनिर्वहणं। वर्णशुक्लो रसस्पर्शो जले मधुरशीतलो इति कारिका वर्तते। जले वर्णः शुक्लः, जले रसस्पर्शो मधुरशीतलो क्रमेण स्वीक्रियते। रसः मधुरः, स्पर्शः शीतलः। तथा च जले शुक्लवर्णः वर्तते, जले मधुररसः वर्तते, जले शीतलस्पर्शश्च वर्तते। जले शुक्लवर्णः, मधुररसः, शीतलस्पर्शश्च समवायसम्बन्धेन वर्तते। जलं निरूपयति वर्णः शुक्लः इति जलं निरूपयति। प्रथमं जलत्वजातिसिद्धेः जलप्रमाणार्थं जलनिरूपणार्थं निरूपयति। तत्र स्नेहसमवायिकारणतावच्छेदकतया जलत्वजातिसिद्धिः। स्नेहं जले स्नेहः वर्तते इति, जले एव स्नेहः वर्तते इति अस्माभिः पठितमेव। अतः स्नेहसमवायिकारणतावच्छेदकतया स्नेहस्य समवायिकारणता किं, तेन अवच्छेदकेन जलत्वजातिः सिद्धिः। यदि स्नेहः अस्ति चेत् तस्य कारणं भवेत् खलु, स एव कारणेन तेनैव कारणेन जलत्वजातेः सिद्धिः भवति इति। यद्यपि स्नेहत्वं नित्यानित्यवृत्तितया न कार्यतावच्छेदकं, तथापि जन्यस्नेहत्वं तथा बोध्यं। स्नेहसमवायिकारणता अवच्छेदकतया इति उक्तं खलु। अवच्छेदकत्वं कुत्र वर्तते? अन्योनानतिरिक्तसम्बन्धे भावे एव खलु वर्तते। यदि पृथिव्यां पश्यामः चेत् पृथिव्यां पाकम् अस्ति। अत्र नित्यपरमाणुषु अपि अनित्यः पाकजेन उत्पद्यते। जले तु पाकं नास्ति, अनित्यः उत्पद्यते कदापि न। यावत्पर्यन्तं नित्यः वर्तते, नित्यं न नश्यते, पुनः नूतनं न उत्पद्यते, तत्र तु नित्यं न नश्यते। अतः परमाणुजले तु नित्यस्नेहः एव वर्तते। गणकप्रभृतिजलेषु जन्यस्नेहः एव वर्तते। अतः किं वदति, यद्यपि स्नेहत्वं नित्य अनित्यवृत्तितया न कार्यतावच्छेदकं। प्रथमं यदि वयं जन्यस्नेहत्वं तत्र वदामः, जन्यस्नेहत्व अवच्छेदकतया वयं वदामः। जन्यस्नेहस्य अवच्छेदकतया जन्यजलत्वजातिसिद्धिः भवति, किन्तु जलत्वजातिसिद्धिः तु न भवति। अन्योनान्तरिक्तवृत्तिता तत्र नास्ति इति कारणात् तत्र अवच्छेदकता न सम्भवति। अतः परमाणु जलत्वं न स्यात्, जलमेव न स्यात् खलु। यतः तत्र जन्यस्नेहः न वर्तते, नित्यस्नेहः एव वर्तते। तस्य च नित्यस्य स्वरूपयोग्यत्वे फलम् अवश्यं भाविन नियमात् इति चेत् नियमः अस्ति, यदि नित्ये स्वरूपयोग्यत्वं वर्तते, तादृशस्नेहः वर्तते इति स्वरूपयोग्यत्वं तत्र वर्तते चेत् तदा फलम् अवश्यं सम्भावनीयं, कदापि तत्र फलं भवेत्, कदापि तत्र स्नेहः स्यात् इति चेत् तन्नियमः अत्र नास्ति इति ग्रन्थकारः स्पष्टरूपेण वदति। इति चेत् न, यतः जन्यस्नेहजनकतावच्छेदकतया, यतः तदा तु न भवति, जन्यस्नेहं कदापि तत्र न भवति। अतः जन्यस्नेहजनकतावच्छेदिकायाः जन्यजलत्वजाते सिद्धौ तदवच्छिन्न जनकतावच्छेदकतया जलत्वजातिसिद्धिः। तदा अस्माभिः किं करणीयं, जन्यस्नेहत्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यतानिरोधित तादात्म्यसम्बन्धावच्छिन्न कारणता कुत्र वर्तते? जन्यजलत्वे वर्तते। तेन जन्यजलत्वसिद्धिः भवति। तदनन्तरं किं कुर्मः, जलत्वजातेः सिद्धौ तदवच्छिन्न जनकतावच्छेदकतया जलत्वजातिसिद्धिः। तदवच्छिन्नजनकतावच्छेदकतया इत्युक्ते जन्यजलत्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यता निरूपितकारणता कुत्र वर्तते? तादात्म्यसम्बन्धावच्छिन्न कारणता तत्र जलत्वे वर्तते। एवं जलत्वजातिसिद्धिः करणीयम् अस्ति। शुक्लरूपमेव जलस्येति दर्शयितुं वर्णः शुक्लः इति न तु शुक्लरूपवत्वं लक्षणं। वर्णः शुक्लः उक्तं खलु,
शुक्लरूपवर्णत्वमेव जलस्य लक्षणम् इति वदामः चेत् एवं न तस्य रूपम् उक्तं न तु लक्षणम् उक्तं श्वेतः शुक्लरूपं पृथिव्यामपि अस्ति शुक्लरूपं तेजसि अपि अस्ति तत्र अतिव्याप्तिः भवति तेन लक्षणं न घटति तत्र अतः शुक्लरूपवत्वं लक्षणं कदापि नास्ति किन्तु जले शुक्लरूपमेव वर्तते इति दर्शयितुमेव वर्णः शुक्लः इति तत्र उक्तम् आसीत् अथवा तदा किं लक्षणं भवेत् इति चेत् वदति अथवा नैमित्तिकद्रवत्ववद्वृत्ति रूपवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वम् इति एकं लक्षणं द्वितीयमपि अस्ति प्रथमं लक्षणम् एवम् उक्तं यदा ये जन्यजलत्वावच्छिन्नं वयं वदामः खलु तस्य कारणता वर्तते चेत् अन्त्यावयवी जले अन्त्यावयवी वर्तते खलु सर्वत्र अन्त्यावयवी इत्युक्ते महाजलम् इत्युक्ते तत्र कथं तस्य कारणता कुत्र वर्तते इत्युक्ते सर्वत्र जले जलान्तरसंयोगेन महज्जननयोग्यता सत्वात् अन्त्यावयविनि महाजले जलत्वं सिद्ध्यति तत्र जलत्वसिद्धिः कथं महावयविनि अन्त्यावयविनि महाजले इत्युक्ते तत्र च कारणता न भवति खलु तत्र केन कारणतया कया कारणतया तत्र सिद्धिः भवति जलत्वम् इत्युक्ते तत्र जले जले तु सर्वत्रापि जलान्तरसंयोगेन नूतनं जलं सदा सर्वदा उत्पद्यते एव तेन तत्रापि जलत्वं सिद्ध्यति इति अत्र किम् उक्तम् अथवा नैमित्तिकद्रवत्ववद्वृत्ति रूपवद्वृत्ति द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वम् इति प्रथमं लक्षणं वर्तते नैमित्तिकद्रवत्ववद् आवृत्ति इति प्रथमं नैमित्तिकद्रवत्वं कुत्र वर्तते द्वयोः स्थाने अस्माभिः पठितं पृथिव्यां वर्तते घृतादौ वर्तते लघु तत्र अस्माभिः पठितं तेजसि वर्तते द्रुतस्वर्णं अस्माभिः दृष्टम् अतः अस्माकं लक्षणं तेजसि न गच्छेत् पृथिव्यामपि न गच्छेत् तयोः वारणं स्यात् अतः प्रथमं पदं किमुक्तं नैमित्तिकद्रवत्ववद् आवृत्ति नैमित्तिकद्रवत्वं तयोः वर्तते कयोः वर्तते पृथिव्यां वर्तते अथ च तेजसि वर्तते अतः नैमित्तिकद्रवत्ववद् आवृत्तिः तेषु न स्थातव्यं तत्र आवृत्तिः स्यात् रूपवद्वृत्ति रूपं कुत्र वर्तते जले वर्तते पृथिव्यां वर्तते तेजसि च वर्तते रूपवद्वृत्ति तु जले वर्तते रूपवद्वृत्ति नैमित्तिकद्रवत्ववद् आवृत्ति वर्तते जले रूपवद्वृत्तिः वर्तते अतः द्रव्यत्वसाक्षाद्व्याप्यजातिमत्वम् अत्र साक्षात् पदस्य किम् आवश्यकम् इत्युक्ते साक्षात् इत्युक्ते तत्र तद्व्याप्यत्वे सति तद्व्याप्य व्यापकत्वं साक्षात् इति कृतं यदि सुलभतया वयं ग्रहणार्थम् एवं चिन्तयामः इम्मीडियेट् बोलते हैं खलु इम्मीडियेट् इति उच्यते खलु तदैव यदि द्रव्यत्वम् अस्माभिः दृष्टमेव द्रव्यत्वं व्यापकं भवति द्रव्यत्वस्य व्याप्यवृत्तयः पृथिवीत्वं वर्तते जलत्वं वर्तते तेजस्त्वं वर्तते सर्वमपि वर्तते द्रव्येषु तदा वर्तते अतः व्यापकं द्रव्यत्वे पृथिवीत्वं व्याप्यं भवति पृथिवीत्वे घटत्वमपि व्याप्यं भवति किन्तु घटत्वम् अत्र न स्वीकरणीयं साक्षात् व्याप्य इत्युक्ते द्रव्यत्वानन्तरं किं वर्तते द्रव्यत्वानन्तरं पृथिवीत्वमेव वर्तते खलु तादृशपृथिवीत्वमेव तत्र स्वीकरणीयं भवति तत्र घटत्वं न स्वीकरणीयं भवति तदा किमर्थं तत् लक्षणम् उक्तं चेत् तद्व्याप्यत्वे सति तद्व्याप्ये व्यापकत्वम् इत्युक्ते पृथिवीत्वं द्रव्यत्वव्याप्यं खलु द्रव्यत्वव्याप्यादिकं घटत्वादिकं तदव्याप्यं भवति यतः घटत्वनिरूपितव्याप्यता पृथिवीत्वे नास्ति यतः घटत्वाभावदेशेषु अपि पृथिवी वर्तते एवं तदा साक्षात् पदस्य लक्षणम् एवं क्रियते तद्व्याप्यत्वे सति तद्व्याप्य अव्याप्यत्वम् इति अतः वयं तत्र पृथिवीत्वमेव अत्र जलत्वमेव यत्र पृथिवी वर्तते तत्र पृथिवीत्वम् इदानीं जलविषयकारणम् अतः नैमित्तिकद्रवत्ववद् आवृत्ति जले वर्तते
रूपवद्वृत्ति जले वर्तते द्रव्यत्व साक्षात् नेक्स्ट इमीडिएट तदा द्रव्यत्व साक्षात् व्याप्य जातिमत्वमपि वर्तते अतः जलस्य लक्षणं किं भवति नैमित्तिकद्रवत्ववद्वृत्ति आवृत्ति रूपवद्वृत्ति द्रव्यत्व साक्षात् व्याप्य जातिमत्वम् अन्यदा नैमित्तिकद्रवत्वं स्वीकृत्य एवम् उच्यते अन्यद् लक्षणं किं भवति वर्णं स्वीकृत्य उच्यते अभास्वरशुक्लेतररूप असमानाधिकरणरूपवद्वृत्ति द्रव्यत्व साक्षात् व्याप्य जातिमत्वं वा तदर्थः अभास्वरशुक्ल इतररूप असमानाधिकरणम् अभास्वरशुक्ल इतररूपम् अभास्वर शुक्लं त्यक्त्वा तद्भिन्नम् अन्यायम् अभास्वर शुक्ल इतररूपं किं भवति कुत्र कुत्र वर्तते अभास्वर शुक्ल इतररूपं पृथिव्यां वर्तते तेजसि वर्तते तेजसि भास्वर शुक्लं वर्तते पृथिव्यां तु शुक्लं वर्तते अन्यद् रूपमपि वर्तते अतः पृथिव्यां तेजश्च वर्तते तत्र समानाधिकरणं स्यात् तत्र समानाधिकरणं न भवेत् पृथिव्यां च तेजसि च यदा पूर्वलक्षणे उक्तं तदेव अत्रापि रूपवद्वृत्ति रूपं स्यात् द्रव्यत्व साक्षात् व्याप्यमत्वं वा तदर्थः एवं किमर्थं साक्षात् व्याप्यजातिमत्वस्य अत्र किम् आवश्यकं द्रव्यत्वव्याप्यजातिमत्वं वदामः इत्युक्ते पृथिव्यामपि स्फटिकादौ नास्ति अतिव्याप्तिः स्यात् स्फटिकम् अभास्वरशुक्लरूपमेव वर्तते पृथिव्याम् अतः लक्षणे किं भवति अभास्वर शुक्ल इतर रूप समान असमानाधिकरणं स्फटिके वर्तते रूपवद्वृत्ति स्फटिके वर्तते अतः द्रव्यत्व व्याप्यजातिमत्वम् उक्तं चेत् स्फटिकादौ अतिव्याप्तिः साक्षात् पदेन पृथ्वीत्वेव भवति स्फटिकादौ न भवति अत एव साक्षात् पदस्य तत्र आवश्यकता वर्तते स्वरूपमेव जलस्येति दर्शयितुम् उक्तं वर्णः शुक्लः इति न तु शुक्लरूपम् एतत्तु अस्माभिः पठितमेव अस्ति रसस्पर्शः जलस्य मधुर एव रसः शीत एव स्पर्शः इति वक्तुमेव शीतस्पर्शः मधुररसः इत्युक्तम् अस्ति तस्य लक्षणम् एवमपि कर्तुं शक्यते नैमित्तिकद्रवत्वेन एकं लक्षणम् अस्माभिः उक्तं तदनन्तरम् अस्माभिः किम् उक्तम् अभास्वरशुक्लेतररूपेण अभास्वर रूपः वर्णः शुक्लः इति उक्तं तदर्थमपि एकं लक्षणम् उक्तम् इदानीं रसविषये स्पर्शविषये अपि लक्षणम् उच्यते तिक्तरसवद् आवृत्ति मधुरवद्वृत्ति द्रव्यत्व साक्षात् व्याप्य जातिमत्वं तदर्थः तिक्तरसवद् आवृत्ति तिक्तरसं कुत्र वर्तते पृथिव्यां वर्तते अतः तिक्तरसवत् आवृत्ति तिक्तरसं तत्र न स्यात् मधुररसवत् वृत्ति कुत्र वर्तते जले तिक्तरसं वर्तते वा नास्ति मधुररसवत् वृत्ति वर्तते वा न वा वर्तते अतः द्रव्यत्व साक्षात् व्याप्य जातिमत्वम् इत्यपि लक्षणं क्रियते यतः साक्षात् पदस्य आवश्यकता अत्र उच्यते तेन शर्करादौ नातिव्याप्तिः यदि एवं वदामः शर्करा अस्ति शर्करायां तिक्तरसवत् आवृत्ति वर्तते मधुररसवत् वृत्ति वर्तते द्रव्यत्व व्याप्य जातिमत्वमपि वर्तते किन्तु द्रव्यत्व साक्षात् व्याप्य जातिमत्वं नास्ति साक्षात् व्याप्यत्वं तु पृथिवीत्वे गच्छति अतः नाति व्याप्तिः तथैव शीतस्पर्शं तत् स्वीकृत्यापि लक्षणम् उच्यते शीत इतरस्पर्शवद् आवृत्ति स्पर्शवद्वृत्ति द्रव्यत्व साक्षात् व्याप्य जातिमत्वं तदर्थः शीत इतरस्पर्शवद् आवृत्ति केवलं शीतस्पर्शः एव स्यात् शीत इतरस्पर्शः उष्णस्पर्शः वा अनुष्ण अशीतस्पर्शः वा न उक्तं शीत इतरस्पर्शवद् आवृत्ति तेषु न वक्तव्यं स्पर्शवद्वृत्ति किन्तु स्पर्शः तत्र स्यात् तादृशद्रव्यत्व साक्षात् व्याप्यजातिमत्वेन एवमपि लक्षणं क्रियते न शुक्लरूपमेवेति कुतः कालिन्दीजलादौ नीलिम उपलब्धेरिति चेन्न नीलजनकतावच्छेदिकायाः पृथिवीजातेः अभावात् जले नीलरूप असम्भवात् कालिन्दीजले नीलत्वप्रतीतिः तु आश्रय औपाधिकी
अत एव वेति विक्षेपे धवलिम उपलब्धिः शुक्लरूपमेव इति कथं वक्तुं शक्यते? यतः कालिन्दीजलं यमुनाजलम् अस्ति खलु, तत्र तु नीलमेव दृश्यते खलु। जलं तु नीलमेव, यमुनायाः जलं नीलमिति सर्वं जानन्ति। अतः कालिन्दीजलादौ नीलिम उपलब्धेः इति चेत् निरश्यति ग्रन्थकारः नीलजनकतावच्छेदिका का भवति? पृथिवी एव भवति। पृथिव्यामेव नीलवर्णः वर्तते, जले नीलवर्णः नास्ति। तादृश पृथिवीत्वजातिः जले अभावात्, पृथिवीत्वजातिः जले वर्तते वा? न वर्तते। अतः नीलरूप असम्भवात्, जले नीलरूपस्य असम्भवात् कालिन्दीजले नीलत्वप्रतीतिः। कालिन्दीजले नीलं कदा दृश्यते खलु, तत्तु आश्रय औपाधिकी इति उच्यते। तदा किमुच्यते? आश्रय औपाधिकी इत्यस्य अर्थः कः इति आश्रयसंयोगेन, पृथिव्याम् आश्रितः खलु, आश्रयसंयोगेन जलस्य आधारभूतं पृथिवी तत्र वर्तते खलु अन्तः। तादृश आधारात्मिका पृथिव्याः कृष्णवर्णत्वं, तेनैव जलमपि नीलवर्णेन कृष्णवर्णस्यापि नीलम् इत्येव उच्यते संस्कृते। अतः कृष्णवर्ण पृथिवी तत्र अस्ति, तेन जलसंयोगः भवति। अतः एव नीलरूपप्रतीतिः एव, नीलरूपस्य प्रतीतिः एव, किन्तु जलं तु नीलं नास्ति। अत एव वियति विक्षेपे, यदि जलं स्वीकृत्य, यमुनायाः जलमस्ति स्वीकृत्य प्रक्षापयामः, तदा तु तत्र धवलिम उपलब्धिः। धवलिम इत्युक्ते अभास्वरशुक्लरूपं, न तु भास्वरशुक्लरूपं वा शुक्लरूपम्, अभास्वर। अतः धवलिम उपलब्धिः तत्र भवति। अतः किं? जले तु नीलरूपं नास्ति, दृश्यते। किमर्थं दृश्यते? तत्र आश्रितपृथिव्याः वर्णः कृष्णवर्णः। अत एव यमुनाजलेपि नीलवर्णः दृश्यते, कृष्णवर्णः दृश्यते इति ग्रन्थकारस्य अभिप्रायः तदासीत्। अनन्तरम् अथ जले माधुर्ये किं मानं? न हि प्रत्यक्षेण कोऽपि रसः तत्र अनुभूयते। जले माधुर्यं मधुररसः इति उच्यते, तत् प्रमाणं किम्? न हि प्रत्यक्षेण कोऽपि रसः तत्र अनुभूयते। यदि वयं जलं पिबामः, प्रत्यक्षेण तत्र कोऽपि रसः अनुभूयते वा? मधुरं वा तिक्तं वा किमपि रसं तु तत्र न अनुभूयते खलु इत्युच्यते चेत्, तदा यदि वदामः न च नारिकेलादौ माधुर्यम् उपलभ्यते एव इति वाच्यम्, अन्यः वदति न नारिकेलजले तु माधुर्यम् अस्ति, अतः जले माधुर्यम् इति वदति चेत् तदपि नास्ति। यतः तस्य आश्रय औपाधिकत्वात्, तस्य नारिकेलजलस्यापि नारिकेले वर्तते, नारिकेलं पृथिव्याः अंशः, पृथिव्यां वर्तमान नारिकेले वर्तमान मधुरतायाः तत् स्वीकृत्य एव जलमपि मधुरं वर्तते। आश्रय औपाधिकत्वादेव तत्र मधुररसः प्रतीयते इति। अन्यथा यदि न वदामः, न एवं वयं न स्वीकुर्मः इति कश्चन वदति चेत्, अन्यथा जम्बीरजलादौ आम्लरसोपलब्धेः आम्लादिमत्वमपि स्यात्। अन्यः वदति न इदानीं भवान् एवं वदति चेत् अहं वदामि जम्बीरफलम् अस्ति खलु, जम्बीरफले रसम् आम्लम्, अतः जले आम्लरसमपि स्यात्, एवं वक्तुं शक्यते खलु। अतः इति चेत् न, एवं नास्ति। नारिकेलजले माधुर्यता नास्ति, जम्बीरजलेपि आम्लता नास्ति। कथम् इत्युक्ते आश्रय औपाधिकत्वात्, पृथिवीत्वे तत्र कः रसः वर्तते इति कारणात् आश्रय औपाधिकत्वादेव तयोः रसनिर्णयः तत्र भवति। तत्र यदि जलं मधुरम् इति कथम् उच्यते इत्युक्ते हरितक्यादि भक्षणस्य जलरस अभिव्यञ्जकत्वात्। यदि हरितकं फलम् आम्लं खादामः, तदनन्तरं यदि जलं पिबामः, जलं मधुरं भवति। यदि आम्ले तु कषायरसः, तिक्तरसः, कषायरसः वर्तते खलु,
तदनन्तरं कषायरसानन्तरं खादनानन्तरं तत्र जलपानेन तत्र मधुररसः तत्र अभिव्यञ्जकः भवति। अतः सः जलस्य लक्षणं स्वीकर्तुं शक्यते इति। तदा अन्यः वदति हारीतक्यामेव इति यदा वयं खादामः दन्तेषु तस्य हारीतकी आम्लस्य किञ्चित् कणानि वर्तन्ते। तत्र ऊष्मसंयोगात् तत्रापि तेजस्संयोगः वर्तते खादने तु दन्तेषु तत्र तेजस्संयोगेन रसान्तर उत्पत्तिः स्यात्। अत एव तत्र माधुर्यं लभ्यते इति चेत् इति न वाच्यम् एवं न वाच्यं भवति। किमर्थं न वाच्यं कल्पनागौरवात् यदि अत्र हरितक्यामेव इति नास्ति। यदि अतीव पिपासितः जनः यदा जलपानं करोति तस्यापि मधुररसम् अभिव्यञ्जकं भवति। तत्रापि अभिव्यञ्जकमेव भवति अतीव पिपासितस्य। अतः तत्र जलस्य रसं मधुरम् इत्येव स्वीकरणीयम्। पृथिवीत्वस्य आम्लादिजनकतावच्छेदकत्वाच्च जले न आम्लादिकम्। आम्लादिजनकत्वं यदि आम्लरसं तत्र पृथिवीत्वे वर्तते इति वक्तुं नास्ति। पृथिवीत्वस्य आम्लादिजनकतावच्छेदकत्वात् तत्र आम्ले पृथिवीत्वस्य आम्लजनकतावच्छेदकं खलु। आम्लस्य जनकता पृथिव्यां वर्तते, तत्र जले नास्ति आम्लस्य जनकता। अतः जले आम्लादिकं न वर्तते, केवलं मधुररसः एव उक्ते। जम्बीररसादौ अपि आश्रय औपाधिः तथा प्रतीतिः। यदा तस्य नारिकेलजले वर्तते तदेव अत्रापि जम्बीररसादौ आश्रय औपाधिः तेन तया कारणतया एव तथा प्रतीतिः तत्र स्यात् इति ग्रन्थकारस्य आशयः। स्नेहस्तत्र द्रवत्वं तु सांसिद्धिकम् उदाहृतम् इति कारिका। तत्र द्रवत्वमपि अस्ति लक्षणं। द्रवत्वमपि जलस्य लक्षणं भवितुमर्हति। स्नेहस्तत्र द्रवत्वं तु सांसिद्धिकम् उदाहृतं। तत्र स्नेहः वर्तते, सांसिद्धिकं द्रवत्वमपि वर्तते। नैमित्तिकद्रवत्वं कुत्र वर्तते? पृथिव्यां वर्तते, तेजसि वर्तते। धृतसुवर्णादौ तेजसि वर्तते, घृतादौ पृथिव्यां वर्तते। अतः सांसिद्धिक स्वाभाविकद्रवत्वं कुत्र वर्तते इत्युक्ते जले वर्तते। एवं जन्यशीतस्पर्शजनकतावच्छेदकं जन्यजलत्वं तदवच्छिन्नजनकतावच्छेदकं जलत्वं भवति। यदा शीतस्पर्शं स्वीकृत्य वयं लक्षणं कर्तुम् इच्छामः तदा एव जन्यशीतस्पर्शजनकतावच्छेदकं जन्यजलत्वं तदर्थं शीतस्पर्शत्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न कारणता जन्यजलत्वे जन्यजलत्वावच्छिन्न समवायसम्बन्धावच्छिन्न कार्यतानिरूपित तादात्म्यसम्बन्धावच्छिन्न कारणता जलत्वे इत्यपि वक्तुं शक्यते। घृष्टचन्दनादौ तु शैत्योपलब्धिः चन्दनान्तर्वर्ती शीततर सलिलस्यैव। घृष्टचन्दनादौ शीतलत्वं वर्तते। श्लोकमपि अस्ति, चन्द्रे चन्दने च शीतलत्वं सताङ्गतिः इति कश्चन श्लोकः वर्तते। एवं चन्दने अपि शीतलता वर्तते, चन्द्रे अपि शीतलता वर्तते इति उक्तिः अस्ति प्रपञ्चे। किन्तु किं वर्तते? चन्दनादौ यः शीतः अस्माभिः अनुभूयते प्रतीयते तत्तु शैत्य उपलब्धिः तत्र चन्दन अन्तर्वर्ति शीततरसलिलस्यैव। चन्दनवृक्षे अन्तर्वर्ति शीततरसलिलस्य सर्वे देहे तु केवलम् एक एव वर्तते इति नास्ति। भूतानां संयोगेनैव देहः भवति। वृक्षस्य देहः वा भवतु, नरस्य देहः वा भवतु। किन्तु प्राधान्येन किं वर्तते इति अस्माकं शरीरे अपि जलमपि अस्ति, तेजः अपि अस्ति, पृथिवीत्वमपि अस्ति, सर्वमपि अस्ति। किन्तु पृथिवीत्वम् आधिक्येन वर्तते, अतः पार्थिवं शरीरम् इत्युक्ते। तथैव वृक्षस्य शरीरे अपि जलमपि वर्तते, तस्य अन्तर्वर्ति शीततरसलिलं तत्र वर्तते। जलस्य स्पर्शः शीतस्पर्शः इत्युक्तं खलु तत्र वर्तते। तेन कारणादेव चन्दने तदा शीतलत्वस्य प्रतीतिः। तदेव
तेजस्संयोगात् जले उष्णप्रतीतिः अपि औपाधिकी स्फुटैव। यदि उष्णजलम् अस्ति, यदि सूर्यरश्मितप्त उष्णजलं भवेत् या अधिश्रेण्याम् उष्णजलं भवेत् किमपि भवेत्, तत्र उष्णप्रतीतिः जलस्य औपाधिकी एव। कालान्तरेण तत्तु शीततरमेव भवति। अतः यतः तत्र पाकं तु न भवति, रसान्तर उत्पत्तिः न स्यात्, केवलं तदेव रसः वर्तते। तत्र पाक असम्भवात् उष्णजलत्वं वा शैत्यजलत्वं वा शैत्य उपलब्धिः चन्दनान्तर्वर्ति शीततरसलिलस्य। यद्यपि चन्दनं पृथिवीत्वेन वर्तते, पृथिव्यां वर्तते, तस्य शैत्यं कदा लभ्यते, तस्य शीतत्वं कथं लभ्यते इत्युक्ते चन्दनान्तर्वर्ति जलस्य शीतस्पर्शता खलु, जलस्यैव कारणेन तत्र चन्दने शैत्य उपलब्धिः स्यात् इति। स्नेहस्तत्रेति घृताधावपि तदन्तर्वर्ति जलस्यैव स्नेहः। यदा घृतादावपि, घृतादौ इत्युक्ते पृथ्वीत्वमेव घृतादौ वर्तते खलु नैमितिकद्रवत्वेन, तत्रापि तदन्तर्वर्ति जलरूपं द्रवत्वरूपं वर्तते खलु, तेनैव स्नेहः वर्तते। जलस्य स्नेहसमवाये कारणत्वात् यत्र जलं वर्तते तत्र स्नेहसमवायिकारणं तु वर्तते एव, तेन जल एव स्नेहः इति मन्तव्यं। तेन जले एव स्नेहः इति अस्माभिः निश्चेतव्यम् अस्ति। द्रवत्वमस्ति, सांसिद्धिकद्रवत्वं जातिविशेषः प्रत्यक्षसिद्धः। यदा नैमित्तिकद्रवत्वोक्तं तदेव सांसिद्धिकद्रवत्वोक्तं, द्वयमपि जातिविशेषाः भवन्ति, तत्र भवितुमर्हति भवतः ते। तदा प्रत्यक्षसिद्धः तदवच्छिन्नजनकतावच्छेदकमपि तदेव भवति। एवं सांसिद्धिकद्रवत्वोक्तमपि यदा अन्यत्र उक्तं तदेव जन्यसांसिकद्रवत्वावच्छिन्नसमवायसम्बन्धावच्छिन्नकार्यतानिरूपितकारणता जन्यजलत्वे वर्तते, जन्यजलत्वावच्छिन्नसमवायसम्बन्धावच्छिन्न कार्यतानिरूपितकारणता जलत्वे वर्तते इति तथा वक्तुं शक्यते। तैलादावपि जलस्यैव द्रवत्वं, तैलादौपि जलस्यैव द्रवत्वं, जल अन्तर्वर्ति जलेनैव तैलादौ जलत्वम् इत्युक्तं। यदि जलम् अस्ति चेत् अग्नेः नाशः भवेत्। अत्र तैलादौ यदि जलं स्यात् तत्र प्रवर्तकः वह्निः कथं वर्धते इत्युक्ते स्नेहप्रकर्षेण, तत्र स्नेहः प्रकर्षेण वर्तते इति कारणात् दहनानुकूल्यम् इति वक्तव्यम्। अन्यत् इदानीं पश्यामः, नित्यतादिप्रथमवत् किन्तु देहम् अयोनिजम् इन्द्रियं रसनं सिन्धुः इमादिर्विषयो मतः। प्रथमवत् इत्युक्ते पृथिवीवत् इत्यर्थः, पृथिव्या इव इत्यर्थः। तथा हि जलं द्विविधं, नित्यम् अनित्यं च। नित्यं परमाणुरूपं द्विणगादिपर्वतं सर्वम् अनित्यं, अवयवसंवेदनमपि भवति, अनित्यमपि त्रिविधं भवति शरीरे इन्द्रियविषयभेदात्। तत् अस्माभिः पठितमेव सर्वत्र। पृथिवीतः यः विशेषः तमाह, किन्तु पृथिवीतः अत्र विशेषः कः? अतः तदेव उच्यते देहम् अयोनिजं। पृथिव्यां तु देहं योनिजम् अयोनिजम् इति भेदः अस्ति। जले अयोनिजमेव शरीरः, जलीयं शरीरम् अयोनिजं, तत्तु वर्णलोके प्रसिद्धम् इत्युक्तम् आसीत्। इन्द्रियमिति जलीयम् इत्यर्थः। इन्द्रियम् इत्युक्ते जलीयम् इन्द्रियं। तथा हि रसनं जलीयं, रसनेन्द्रियं जलीयं। तस्य लक्षणं किं? गन्धाद्यव्यञ्जकत्वे सति रसव्यञ्जकत्वात् सत्तु रसाभिव्यञ्जक उदकवत्। रसनं किं करोति? गन्ध आदि अव्यञ्जकत्वं। गन्धादीनां व्यञ्जकं भवति वा रसने? गन्धादीनां व्यञ्जनं तु न भवति, तत्तु घ्राणेन्द्रियेणैव भवति। गन्धादि अव्यञ्जकत्वे सति रसव्यञ्जकत्वात् केवलं रसस्यैव तत्र पृथिव्याभिव्यञ्जकं भवति, तदिन्द्रियमेव जले। तत्र रसनम् इन्द्रियं जलीयम् इन्द्रियं भवति। यदा तत्र दृष्टान्तं दत्तं सत्तु रसाभिव्यञ्जक उदकवत् इति। यदा सत्तुरसस्य प्रत्यक्षज्ञानोत्पादकम् उदकं गन्धरूपादिस्पर्शादिकं कदापि न जन्यते, केवलं सत्तुरसस्यैव प्रत्यक्षजनकत्वात् जलसमवेतद्रव्यं भवति तत्र। तथैव अत्रापि
रसनेन्द्रिय चतुरसाभिव्यञ्जकत्वात् रसमेव व्यञ्जयति स एव रसनं जलीयम् इन्द्रियम् इति। रसनेन्द्रियसन्निकर्षव्यभिचारवारणाय द्रव्यत्वं देयम्। यदा सर्वत्र अस्माभिः दृष्टं यदा रसनेन्द्रियलक्षणं रसनेन्द्रियसन्निकर्षे अपि भवितुम् अर्हति। अतः सन्निकर्षे व्यभिचारवारणाय इत्युक्ते हेतुरस्तु साध्यं मास्तु। चतुरसाभिव्यञ्जकोदकवत् इति हेतुः अस्तु रसव्यञ्जकगन्धाद्यव्यञ्जकत्वे सति रसव्यञ्जकत्वात् इति हेतुः अस्तु, किन्तु जलीयं न स्यात्। तदेव व्यभिचारः। तदेव व्यभिचारवारणाय किं वक्तव्यं? द्रव्यत्वं देयं। द्रव्यत्वे सति गन्धाद्यव्यञ्जकत्वे सति रसव्यञ्जकत्वात् चतुरसाभिव्यञ्जकोदकवत् इति लक्षणं कुर्मः। यतः तत्र सन्निकर्षे द्रव्यत्वं नास्ति, द्रव्यत्वे सति इति विशेषणेन तत्र व्यभिचारवारणं भवति इति जलेन्द्रिय निरूपणं। विषयं दर्शयति सिन्धुरिति। सिन्धुः इत्युक्ते समुद्रः, हिमम् इत्युक्ते तुषारः, आदिपदार्थ सरित्कासारकरकादिः सर्वापि ग्राह्यः। न च हिमकरकयोः कठिनत्वात् पार्थिवत्वम् इति वाच्यम्। हिमम् अस्ति, करकः अस्ति, द्वयोः काठिन्यता वर्तते। काठिन्यं तु जले नास्ति, काठिन्यं तु पृथिव्यामेव अस्ति। अतः हिमं करकः च पार्थिवभागमेव इति वक्तुं शक्यते खलु इत्युक्ते न वाच्यम्, एवं न वाच्यम्। यतः ऊष्मणा विलीनस्य यदि सूर्यरश्मिप्रभा किञ्चित् ऊष्मणा तेजस्संयोगेन यदा हिमं या करक यदा विलीनं भवति तदा तु जलस्य प्रत्यक्षसिद्धिः अस्माभिः भवति दृश्यते एव। अतः यद्द्रव्यं यद्द्रव्यध्वंसजन्यम् इति व्याप्तेः यद्द्रव्यध्वंसजन्यम् इति व्याप्तिः। यद्द्रव्यम् इत्युक्ते यत् जलात्मकं द्रव्यं, यद् द्रव्यध्वंसात् इत्युक्ते यत् हिमाद्यात्मकद्रव्यध्वंसात् जन्यं भवति तज्जलात्मकं द्रव्यं किं भवति? जलस्य उपादानं भवति। उपादानम् इत्युक्ते समवायिकारणं भवति। परमाणुः तत्र उपादेयः भवति इति तत्र विशेषः। व्याप्तेः जल उपादान उपादेयत्वसिद्धेः। उपादेयं किं भवति? समवेतकार्यं परमाणुः भवति। उपादेः किं भवति? समवायिकारणं भवति। अदृष्टविशेषेण द्रवत्वप्रतिरोधात् करकायां काठिन्यप्रत्यस्य भ्रान्तित्वात् अदृष्टविशेषेण दर्शनं न भवति। अतः द्रवत्वप्रतिरोधात् तत्र किञ्चित् प्रतिबन्धकम् अस्ति द्रवत्वे, अत एव करकायां किञ्चित् काठिन्यप्रत्ययः दृश्यते। तत्तु भ्रान्तिरेव, तत्र काठिन्यं नास्ति इति जलविषयं निरूपितं। धन्यवादाः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमः सर्वेभ्यः।